ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखाम् शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम् सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीम् ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। Can start Chandra ji, followed by Sonali, then Shantaji, Geetaji, and finally Renakaji. ध्यानम् ॐ कालाभ्राभाङ्कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि रुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीम् ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। अथ चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीम् ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। अथ चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैर्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनं त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। ध्यानम्। ॐ कालाभ्राभां कटाक्षैरलिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच।
ध्यानम् ओ हरिओम जी। ध्यानम् ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच Must have. From which shloka you have to do? 20. 29th, Sharanji. No, we stopped 20. 27. Yeah, So 27. Yes. ऋषिरुवाच ऋषिरुवाच Yeah, 28 is nothing but Rishiruvacha. yeah. Yes. Rishiruvacha एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैर्कुसुमैर्नन्दनोद्भवैः एवं स्तुतासुरैर्दिव्यैर्कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः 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 एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः
एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यै कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं स्तुतासुरैर्दिव्यै कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः एवं सुरैः स्तुता. का स्तुता? Who was glorified by suraihi? Suraha. Stutim kritavantah. They glorified. Devaha glorified. Asya adhyayasya namakim. What is the name of the chapter? शक्रादय स्तुति. Shakradibihi stutihi nama chaturto dhyayah. Stuti. Devi stuti. That's why this chapter can be done as separately as prayer also. Stuti. So therefore stuta evam stuta in this way, in this manner, by Deva, Suraihi, Tritiya Bhakti, Ramaihi, like that. Stuta, Devi was glorified. This is Karmani Prayoga, Devi. And also Divyaihi Kusumai. Kusuma is flower. By Divya Kusumas, the flowers which are Divya. Nandanodbhavi produced. Udbhava. They are produced, they are Udbhava grown in the garden of the Devas, in the Devaloka. Therefore, it is Divyani Kusumani, divine flowers. Alokika Pushpani. We can take that meaning. By that, Archita, she was done. Archane Puja worshipped. So, Sa Jagatam Dhatri, she is the sustainer of this Jagat. Sa Jagatam Dhatri. Sa Jagatam Dhatri evam Stuta. She who is the Dhatri, the sustainer of this Jagat, was worshipped. And also Gandha Anulepanehi. Anulepana means smeared with Gandha. Gandha is perfumes, divine perfumes. Divyehi Gandha Anulepanehi Archita. She was worshipped by Devas. Then Bhaktya Samastaistrudashair Divyair Dhupaistu Bhaktya Samastaistrudashair Divyair Dhupaistu भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता
भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैर्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता भक्त्या समस्तैर्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् प्राह प्रसाद सुमुखी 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 समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैर्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् भक्त्या समस्तैर्त्रिदशैर्दिव्यैर्धूपैस्तु
दिव्यै धूपैः सुधूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान् Bhaktya samastaihi tridashaihi. Tridasha, the word we have heard in Sanskritam class also. The name of the devas in the Amarakosha, different names, synonyms are given. Tridashaha. Tridashaha is devaha. So samastaihi, samastaha, tridashaha, the entire host of devas, by them, bhaktaihi, bhaktya, by devotion, out of devotion, divyahi dhupaihi, divine incense, incense sticks, dhupita, she was worshipped, dhupita, and prasada sumukhi, nice word, sumukhi, comes in Sarita Sastram also, Narini, Subruhu, Sumukhi is there, Smitamukhi also is there, Sumukhi, prasada sumukhi, sushtu mukam, the face which is pleasant and also graceful, prasada sumukhi, Devi Praha, she told, Samastan Pranatan Suran, to the entire host of devas who worshipped, saluted, prostrated, Pranatan Suran, Devi told, what did she tell? This Devi Mahatmyam is good to chant the whole day. I mean, after each chapter with slowly, not too fast, not too slow. The other pace is okay. After chanting every chapter, some Nevedyam and Dupam and the Karpura, that will be nice. That will create a divine ambience. When you do it in a separate puja room, you just be with yourself, you and Devi, nobody else. But you should have that space, inner space, outer space, for that, away from all the Vyavahara. It's difficult, but it's not impossible. Devyuvacha Varyatam Tridasha Sarve Yadasmatto Bhivanchitam Varyatam Tridasha Sarve Yadasmatto Bhivanchitam. देव्युवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच प्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच विरयतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच प्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् Devi Uvacha Tridashaha Devaha Sarve Tridashaha, all the devas. So these words are spoken by the Devi. Sarve Tridashaha, all the devas. Vriyatam, it's a lot lakara. Vriyatam, with Vruda to choose, like in Kathopanishad comes Vrinu, choose. Ask for boon. Yat asmattaha abhivanchitam. That abhivanchitam, for yat asmattaha, from me, asmat shabda,
then it is one tasil pratyaya from me, asmattaha. Tvattah parataram nasti, comes in Gita. Tvattaha, tvat, yushmad, you, from other than you. Similarly, asmattaha, from me. From me, what you desire, abhivanchitam, what you wish, Diyatam, may you all ask. Then Deva ask. Deva uchuhu, Devaha uchuhu, visarga gone. Okay. Deva uchuhu, Bhagavatya kritam sarvam nakinchadavishishyate. Bhagavatya kritam sarvam nakinchidavashishyate. देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते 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 देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चित् वसिष्यते देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चित् वसिष्यते देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते Bhagavatya by Bhagavati, by Devi, by you, everything is done. What is there left out? Nothing is left out. Na kinchita avashishyate. What we asked for, you have done. This destroying the demons, Mahishasura. So what is there to ask for? Na kinchita avashishyate. Kinchit avashishyate. Next shloka, 35. Yadayam nihatas shatrurasmakam mahishasuraha. यदयं निहतः शत्रुरस्माकं महिषासुरः यदयन्निहतः शत्रुरस्माकं महिषासुरः यदयन्निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयन्निहतः शत्रुरस्माकं महिषासुरः यदयन्निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयं निहतः शत्रुरस्माकं महिषासुरः यदयन्निहतः शत्रुरस्माकं महिषासुरः यदयन्निहतः शत्रुरस्माकं महिषासुरः Deva said, Na kinchit avashishyate, nothing is left out. You have done everything. Is it true? Not true. Kinchit avashishyate. Trump is there, left out. He is the one who has pulled all the countries to war, put the whole world into problem. He is left out. Donald Duck Trump. He has to be finished. All the US presidents are like that. Warmongers. And he wants Nobel Prize. A Nobel Prize. Oh, Nobel pieces of prize. He has bombed a school, 160 children died, and won Nobel Prize for that. இந்த பாவத்துக்குலாம் கண்டிப்பா அனுபவிக்கணும்ல. ஓகே. यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदि चापि वरो देयस्त्वयास्माकं महेश्वरी
यदि चापि वरोदेयस्त्वयास्माकं महेश्वरी यदि चापि वरो देयस्त्वयास्माकं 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 महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदेयस्त्वयास्माकं महेश्वरी यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि देयस्त्वयास्माकं महेश्वरी यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यदयन्निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी यत् अयं निगतः referring to this Shatruhu Mahishasura. Asmakam Shatruhu Ripuhu enemy, this Mahishasura, yet ayam nigataha who was destroyed. So other than what is left or nothing is left out. Yadi cha api varaha deyaha. So if you want to give us boon, Asmakam Maheshwari, yadi varaha deyaha, if boon is to be given to us, then this is the boon what we want. What is that? Next shloka. Samsmrita tvanno imsetha paramapadah. Samsmrita tvanno imsetha paramapadah. संस्मृता त्वन्नो हिंसेथाः परमापदः संस्मृता त्वन्नो हिंसेथाः परमापदः संस्मृता त्वं नो हिंसेत्थाः परमापदः
संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः संस्मृता संस्मृता त्वन्नो हिंसेत्था परमापदः संस्मृता संस्मृता त्वन्नो हिंसेत्थः परमापदः संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः संस्मृता संस्मृता त्वन्नो हिंसेता परमापदः संस्मृता संस्मृता त्वन्नो हिंसेता परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्वमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्वमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्थवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्थवैरेभिस्त्वां स्तोष्यत्यमलानने यश्च मर्त्यस्थवैरेभिस्त्वां तोष्यत्यमलानने यश्च मर्त्यस्थवैरेभिस्त्वां तोष्यत्यमलानने संस्मृता संस्मृता त्वन्नो हिंसेताः परमपदः यश्च मर्त्यस्तवैरेभिस्त्वां तोष्यत्यमलानने संस्मृता संस्मृता त्वन्नो हिंसेताः परमपदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्वमलानने संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वं नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वं नो हिंसेताः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने संस्मृता संस्मृता त्वं नो हिंसेताः परमापदः यश्च मर्त्यस्तवैरेभिस्तां स्तोष्यत्यमलानने
संस्मृता संस्मृता त्वन्नो हिंसेता परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां तोष्यत्य मलानने संस्मृता संस्मृता त्वन्नो हिंसेता परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्य मलानने Samsmrta, Vipsa, repetition. Whenever you are remembered, to make samsmrta, remembered, Devi, that is Sanskrit Shrilinga, samsta. When you are remembered by Naha, no is Naha by us. Then Paramapada, Parama Apad is adversity, difficulty, calamities. Apad, Shrilinga Shabda. Apad, opposite is Sampad, fortune, prosperity. So Apadaha, Paramapadaha, Imsetaha, I think Dhatu is Ims Dhatu, but causative. Cause to hurt, it means destroy. Tum Imsetaha, you destroy the Paramapada, Naha Asmakam, all the difficulties you destroy whenever you are remembered. So it is applicable for us. Imsetaha, Tum, you destroy all the difficulties, adversities. Martyaha is Manushyaha. Yaha stavaihi, ebihi stavaihi, tvam stoshyati. This Yensen is stoshyati plus amalanane. Amalananam, ananam is face. Mara is stains. The stainless face. The one whose face is pure, no stain. Is that Amalanana, Strilinga, Amalanane, Sambodhana. Amalanane. Martyaha, Manushyaha, Yaha Martyaha, that which human being worship you with Ebihi, by this, Ebihi, Stavahi, by this, Ebihi, Stavai, by this, Stava is Shloka or by praise, Stava. To him, what you please give him with, that is said in the next Shloka. Yaha Tasya, that we connected. Tasya vittardi vibhavair dhanadharadi sampada. Tasya vittardi vibhavair dhanadharadi sampada. तस्य वित्तर्धिविभवैर्धनदारादिसम्पदाम् तस्य वित्तर्धिविभवैर्धनदारादिसम्पदाम् तस्य वित्तर्धि विभवैर्धनरादि Dhanadharadi. सम्पदाम् तस्य वित्तर्धि विभवैर्धनदारादिसम्पदाम् तस्य वित्तर्धि विभवैर्धनधारादिसम्पदाम् तस्य वित्तर्धि विभवैर्धनधारादिसम्पदाम् तस्य विद्धर्ति विभवैर्धनधारादिसम्पदाम् तस्य विद्धर्ति विभवैर्धनधारादिसम्पदाम् तस्य वित्तर्धिविभवैर्धनदारादिसम्पदाम् तस्य वित्तर्धिविभवैर्धनदारादिसम्पदाम् वृद्धये स्मत्प्रसन्नात्वं भवेत्था सर्वदाम्बिकये. वृद्धये स्मत्प्रसन्नात्वं भवेत्था सर्वदाम्बिके. वृद्धये स्मत्प्रसन्नात्वं भवेथाः सर्वदाम्बिके वृद्धये स्मत्प्रसन्नात्वं भवेथाः सर्वदाम्बिके वृद्धये स्मत्प्रसन्नात्वं भवेथाः सर्वदाम्बिके वृद्धये स्मत्प्रसन्नात्वं भवेथाः सर्वदाम्बिके वृद्धये स्मत्प्रसन्नात्वं भवेदा सर्वदाम्बिके
वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। वृद्धये स्मत्प्रसन्ना त्वं भवेथास् सर्वदाम्बिके। वृद्धये स्मत्प्रसन्ना त्वं भवेथास् सर्वदाम्बिके। वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य वित्तर्धिविभवैर्धनधारादिसम्पदा वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य वित्तर्धिविभवैर्धनधारादिसम्पदा वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य वित्तर्धिविभवैर्धनदारादिसम्पदां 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 वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। Next person. तस्य विद्धर्ति विभवैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य विद्धर्ति विभवैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। Sorry, I was in mute. Let me chant now. तस्य वित्तर्धि विभवैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य वित्तर्धि विभवैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य वित्तर्धिविभवै धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। तस्य वित्तर्धिविभवै धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। Yah Martyah, the previous line, shloka, last line of the previous shloka. Yah Manushyaha worships you, Stoshyati, worships you, Tasya for him, Vittardi, what is Vittardi? One Sandhi is there. What is a Sandhi? Vittardi. What Sandhi? Anyone? Simple Sandhi. I will not ask any difficult Sandhi. Vitta plus वृद्धि Riddhi. Vitta is wealth. Riddhi is growth. Riddhi means prosperity, fortune, Riddhi. And Vibhavaihi. So Vibhava, that is prosperity. Riddhi. So Vitta is money. Vitta is, you can take to be the money itself. Riddhi is prosperity. So
Vriddhi also can means the you know the Vamsavriddhi. that is also Vriddhi, expansion, Vriddhi. So that is also Vriddhi. Then all the Vibhava, all the Sampat and Dara, the many wives, not only one, many. Daraha is Nitya Bhagavachanam. Daraha only. We don't have Daraha, Daraha. Daraha Nitya Bhagavachanam. So many wives, Devi will give many wives then. Sampadam. Sampadam. So Darari Sampadam. Sampad is prosperity. Sampadam Vriddhaye. Vriddhaye is for the growth of prosperity, Dara, etc. Then with Riddhi, Vibhava, victory, Vibhava, then Dana, money. So Dhanam also is there. Dhanam means Vitta is money. What is Dhanam? Dhanam also money, but not only physical money, money in the form of properties, etc. So Dhana, Dharadi, by all this, Vriddhaye, for the growth of this, Tasya, Asmat Prasanna, Yata Asmat Prasanna Tata. As you were pleased with us, so too you be pleased with those person also who worships you. Always, Sarvada, E Ambike, Tvam Bhavetaha, you be pleased with that person who worships you, who praises you by Stavehi, by these Stava, by these shlokas of the 4th chapter. Bless him with all these things. That is the meaning. So in fact, that is a Shruti, that is the Palashruti. Indirectly, Palashruti are also mentioned. Benefit of chanting this chapter. Rishiruvacha iti prasadita devairjagatorthe tathatmanah iti prasadita devairjagatorthe tathatmanah. ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः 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 इति प्रसादिता जगतोऽर्थे तथात्मनः इति प्रसादिता जगतोऽर्थे तथात्मनः ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप. तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप. तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप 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 तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप
तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप ऋषिरुवाच इति प्रसादिता जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप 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 So Rishi Ruvacha, here the Rishi is not Markandeya. Now the Rishi is that Medas Rishi to whom the king and the merchant approached. That is the Rishi, Medas Rishi. So that is the Rishi. Because the Nripa, the word is Nripa is O king. So therefore the addressing to the king. So iti prasadita devehi, by Deva, she was pleased. So Jagataha arte, for the sake of the Jagat, and for Atmanaha, for one's own. Also Tata, having said, Bhadrakali Devi Antarita Babuva Tirobhuta, she disappeared. Bhadrakali Tiro Babuva Antarita Babuva. Ityetat katitam bhupasambhuta sa yatha pura. Ityetat katitam bhupasambhuta sa yatha pura. इत्येतत् कथितं भूपसम्भूता सा यथा पुरा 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 इत्येतत् कथितं भूपसम्भूता
सा यथा पुरा इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी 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 हितैषिणी देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इत्येतत् कथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी इति एतत् कथितम् इति ये भूप ये राजा जगत्त्रयहितैषिणी देवी सा देवी पुरा. So that Jagattraya, the one who is Hiteshini, who desires, Hita Eshini, one who desires the welfare of all the three worlds. Sa Devi, Deva Sharirebhyaha, from the Deva Sharira. Devi Deva Sharirebhyaha. Deva Sharirebhyaha Pura, before Sambhuta, how she was born. Iti etat katitam, this was told. So Jagattraya Hiteshini Sa Devi Pura, before, from the bodies of the Deva. All the Devas contributed to her Shariram, giving each one their powers, etc. as saw before.
यथा सम्भूता पुरा तत् एतत् कथितं, that is told. Then पुनश्च गौरिदेहात् सा समुद्भूता यथा भवत्, पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत्, पुनश्च गौरी देहात्था समुद्भूता यथाभवत्, पुनश्च गौरी देहात्था समुद्भूता यथाभवत्, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, पुनश्च गौरी देहात् सा समुद्भूता भूता यथा भवत्, पुनश्च गौरी देहात् सा समुद्भूता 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 यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, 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 पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात्था समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात्था समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्, वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः, पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्,
वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः पुनश्च गौरी देहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः पुनश्च सा गौरी samudbhuta antarita sa Devi, that one who disappeared after finishing the job. Again she manifested. What is the purpose? Dushta Daityanam vadaya, for the purpose of destroying the Dushta Daityas, Asuras, which are who are Dushta. Like Shumba Nishumba Yoho. So Shumba Nishumba Yoho vadaya, Dushta Daityanam vadaya, that is the next chapter. So this chapter, Chakradivi Sutihi Nama Chaturtho Dhyayaha, next chapter will be Shumba Nishumba Vada, not immediately. First, the Senadipati Dhumnalochana Vada is there. After that, it comes next, upcoming chapters. So, therefore, next chapter begins Shumba Nishumba Sambhada. I mean, not immediately. First, Dhumnalochana Vardhana, and after that, finally, Shumba Nishumba Vada. I think it must be 7th or 8th chapter. Shumba Nishumba Vada comes later. Chandamunda Vada also is there. Then Nishumba Nishumba Vada. The last shloka of this chapter, 42. Rakshanaaya cha lokanam devanam upakarini. Rakshanaaya cha lokanam devanam upakarini. रक्षणाय च लोकानां देवानामुपकारिणी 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 रक्षणाय च लोकानां देवानाम् उपकारिणी रक्षणाय च लोकानां देवानामुपकारिणी रक्षणाय च लोकानां देवानामुपकारिणी रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ तच्छृणुष्व मयाख्यातं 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 यथावत् कथयामि ते ह्रीं ॐ तच्छृणुष्व महाख्यातं मया यथावत् not maha कथयामि sorry जी not maha kyatam maya kyatam मया ख्यातं तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ तच्छृणुष्व मयाख्यातं
ख्यातं यथावत् कथयामि ते ह्रीं ॐ तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व महाख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व महाख्यातं मया ख्यातं Yes. यथावत् कथयामि ते ह्रीं ॐ Is there any Maha is there book? No, it's Book? Maya. Maya is by me. Maha is means huge. There is no huge akyatam. Maya akyatam only. Okay. रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व महाख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व महाख्यातं मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणे तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ रक्षणाय च लोकानां देवानामुपकारिणे तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ So lokanam rakshanaya, for the protection of the lokas, and devanam upakarini, who does upakara, good upakaram, that is upakarini, who does upakaram, that is good benefit to devas. So that katha maya akyatam yatavat, as it is. Shumba nishumba vada. Tat maya akyatam, it is maya akyatam, it is told by me that you listen. Tat shrunushva yatavat aham kataya yata akyatam, as it was told by me that you listen. Maya akyatam, enumerated by me before that I tell, please listen. So tat shrunushva aham te yatavat katayami. I tell you, yatavat, as it happened. This chapter is concluded. So Shumba Nishumba Vada, Dyaritya Raityanam Vinashaya Lokanam Rakshanaya. As in the Gita, same way. Devanam Upakarini, that Upakarini Devyaha Katha Aham Katayami. Tavat Aham Katayami.
इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये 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 शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। देवी माहात्म्ये देवी माहात्म्ये इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। चतुर्थोऽध्यायः सारी स्लीपी। इति श्रीमार्कण्डेयपुराणे सर्वाणिके मन्वन्तरे सावर्णिके देवी माहात्म्ये late night study is a problem. 11 o'clock G, that's why. I know, yes. चतुर्थोऽध्यायः। इति Can I say? Yeah, please do it. Okay. इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। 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 Sorry, I know your daylight is 1 hour thing advanced, I think. So I want to stop before that. Whatever this chapter is going to end, that's why. Yeah. No problem G, that's okay. And Valaram irundha sari. Navratri also. Valaram irundha sari. And when you go to sleep, you will think of Devi only, don't worry. Yeah, that's Chaitra, Navaratri. Yes, Auspicious. Navratri is going on. Yes. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadah. धन्यवाद धन्यवादः। हरि ओम जी। धन्यवादः शरण्जी।